नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। महात्मागान्धी सर्वकलाशालायाः नव उपकुलपतिस्थाने तात्कालिकतया शिक्षाविचक्षणं डॉक्टर मावूत् महोदयं कुलपतिः श्री राजेन्द्र विश्वनाथ अर्लेकर् नियुक्तवान्। अधुना स्वयं महात्मा कोच्चिन् सांकेतिक सर्वकलाशालायाः केरल सर्वकलाशालायाश्च उन्नतपदवीः अलङ्करोति स्म। विविध विषयेषु 33 वर्षेभ्यः दीर्घकाल अध्यापनपरिचयम् अस्य अस्ति। शिक्षारङ्गस्य बृहत् नेतृत्वपाटवहेतोः 1929 वर्षे शिक्षाविभागेन देवाङ्ग् मेहता विद्याभ्यास नेतृत्वपुरस्कारेण समादृतः आसीत्। देशीय अन्तर्देशीय तलेषु बहवः गवेषणप्रबन्धाः सः प्राकाशयत् स्म। केवलं 20 वयस्कः प्रज्ञानन्द इति भारतीयबालकः नॉर्वे राष्ट्र चतुरङ्गस्पर्धायां किरीटम् अलभत। इदं प्रथमतया एव तमिळ्नाडु चेन्नै देशीयः भारतीयः नॉर्वे चेस् स्पर्धायां विजयपथम् आरोहति। स्पर्धायाः अन्तिमतले जर्मन राष्ट्र चतुरङ्गक्रीडकं महारथं विरुध्य एव सः मौलिं सम्पादितवान्। बहूनि वर्षाणि यावत् नॉर्वे चतुरङ्गक्रीडकजेतारं माग्नस् कार्ल्सन् महोदयं, फ्रांस् राष्ट्र चतुरङ्गतारम् अलिरसे फिरूष महोदयं, विश्व चतुरङ्गक्रीडकं गुगेश महोदयं प्रभृतयः क्रीडकाः अस्य पुरतः पराजितवन्तः। नॉर्वे चेस् स्पर्धा किरीटजेतुः अस्य 70 लक्षं रूप्यकाणि पारितोषिकरूपेण लभेत। अतीतेषु वर्षेषु प्रज्ञानन्द महोदयस्य प्रायोजकः श्री अदानी महोदयः आसीत्। धन्यवादः।